नमो नमः। अहं बन्सी लव्हाळे। मम व्याख्यानस्य विषयः अस्ति रससूत्रविमर्शः। भरतमुनेः रससूत्रं सर्वत्र प्रसिद्धमस्ति। विभावानुभावव्यभिचारी संयोगात् रसनिष्पत्तिः। अस्य सूत्रस्य अर्थः अस्ति विभाव अनुभाव व्यभिचारिणां संयोगः भवति चेत् रसनिष्पत्तिः भवति। अपि च भरतमुनेः मतानुसारं विभाव अनुभाव व्यभिचारी भावाः रसस्य अवयवाः भवन्ति। भरतमुनेः रससूत्रे संयोग एवं निष्पत्ति इति शब्दद्वयस्य व्याख्यातारः चत्वारः आचार्याः सन्ति। तत्र भट्टलोल्लटः, श्रीशङ्कुकः, भट्टनायकः, अभिनवगुप्तश्च एते चत्वारः आचार्याः सन्ति। भट्टलोल्लटस्य उत्पत्तिवादं पश्यामः। अयम् आचार्यः मीमांसकः आसीत्। एतस्य मतम् उत्तरमीमांसा आधारितं भवति। भरतमुनेः रससूत्रे निष्पत्तिः इत्यस्य शब्दस्य अर्थः उत्पत्तिः इति मन्यते। अतः एतस्य मतवादः उत्पत्तिवादः नाम्ना ख्यातः। भरतमुनेः रससूत्रे संयोगपदस्य अर्थः भट्टलोल्लटः सम्बन्धः इति कथयति। सम्बन्धः त्रिधा विभाजितः। तद्यथा प्रथमः उत्पाद्य उत्पादकसम्बन्धः, अर्थात् यस्मिन् सम्बन्धे विभावेन दर्शकेषु रसस्य उत्पत्तिः भवति। द्वितीयः अस्ति गम्यगमकसम्बन्धः, यस्मिन् सम्बन्धे अनुभवद्वारा पात्रं दर्शकस्य समीपे रसम् अभिव्यक्तिकरोति, अर्थात् रसस्य प्रतीतिः भवति। तृतीयः अस्ति पोष्यपोषकसम्बन्धः, यत्र व्यभिचारी भावः रसं पुष्टीकरोति। सर्वोपरि भट्टलोल्लटेन निष्पत्तिः इति शब्दस्य अर्थत्रयम् उक्तम्। तदित्थम् उत्पत्तिः, प्रतीतिः, पुष्टिः। अपि च सम्बन्धत्रयं तत्र उत्पाद्य उत्पादकसम्बन्धः, गम्यगमकसम्बन्धः, पोषकसम्बन्धश्च। नाटके त्रिविधः अंशः भवति, यथा अनुकार्यम्, अनुकर्ता, सामाजिकः। रामसीतादि अनुकार्यम्। अत्र रसः मुख्यरूपेण तिष्ठति। अनुकर्ता नटः नटी, अत्र रसः गौणरूपेण तिष्ठति। तदनु सामाजिकः इत्युक्ते प्रेषकः, दर्शकः, अत्र रसः न तिष्ठति। उत्पत्तिवादस्य प्रमुखः धारणः पश्यामः। भरतमुनेः रससूत्रे विभाव अनुभाव व्यभिचारी भावानां संयोगात् रसनिष्पत्तिः भवति इति मन्यते। अत्र स्थायीभावस्य उल्लेखः नास्ति, यतः रसनिष्पत्तेः मूलाधारः भवति स्थायीभावः। एतत् त्रुटिं दूरीकर्तुं भट्टलोल्लटेन स्पष्टीक्रियते यत् विभावादितत्त्वानां संयोगः स्थायीभावात् सम्भवति। स्थायीभावः यदा भावविभाव अनुभाव व्यभिचारी भावैः मिलित्वा पुष्टः भवति, तदा रसस्य निष्पत्तिः भवति। भट्टलोल्लटेन स्थायीभावः रसश्च पृथक् इति मन्यते। भट्टलोल्लटमतानुसारं रसस्य उत्पत्तिः ऐतिहासिकपात्रेषु भवति। अभिनेता अभिनेत्री केवलं तद् अनुकृतिमात्रं प्रदर्शयति रङ्गमञ्चे। अत्र द्वितीयसिद्धान्तः अस्ति श्रीशङ्कुकस्य अनुमितिवादः।
श्रीशङ्कुकः नैयायिकः आसीत्। यस्य रससूत्रसम्बन्धिमतम् अनुमितिवादः अपि च अनुमानसिद्धान्तः कथ्यते। रससूत्रस्य निष्पत्तिः इत्यस्य अर्थः अनुमितिः इति कथयति। संयोग इत्यस्य अर्थः अनुमाप्य अनुमापकसम्बन्धः। अत्र विभावादि अनुमापकः एवञ्च रसः अनुमाप्यः। अनुमितिवादस्य प्रमुखः धारणः पश्यामः। श्रीशङ्कुकमतानुसारं विभावः स्थायीभावस्य कारणम्, अनुभावः कार्यं, तथा व्यभिचारी भावः तस्य सहचारी। तस्य मतानुसारं स्थायीभावस्य प्रत्यक्षप्रतीतिः असम्भवा भवति। स्थायीभावस्य प्रतीतिः विभाव अनुभाव व्यभिचारिभिः सम्भवा भवति। चित्रतुरगन्यायेन ज्ञानं तथा धूमः अग्नेः उदाहरणद्वारा अनुमानस्य प्रतीतिः भवति। एतद् अनुमानं श्रीशङ्कुकस्य एव मतं। नटस्य कुशलाभिनयं दृष्ट्वा प्रेक्षकः भ्रमवशात् तस्मिन् नटे नायकस्य अनुमानं करोति। अत्र तृतीयः सिद्धान्तः अस्ति भट्टनायकस्य भुक्तिवादः। भट्टनायकः सांख्यवादी भवति। एतस्य सिद्धान्तः भोगवादः उत भुक्तिवादः इति नाम्ना प्रसिद्धः वर्तते। रससूत्रस्य निष्पत्तिः इत्यस्य अर्थः भुक्तिः इति कथयति। संयोगः इत्यस्य अर्थः भोज्यभोजकसम्बन्धः। भुक्तिवादस्य प्रमुखाः धारणाः सन्ति, तत् पश्यामः। भट्टनायकस्य मतानुसारं रसनिष्पत्तेः काव्यास्वादनस्य वा तिस्रप्रक्रियाः विद्यन्ते। तद्यथा अभिधाप्रक्रिया, भावकत्वस्य प्रक्रिया नाम भावना, भोजकत्वस्य प्रक्रिया व्यापारः वा। भट्टनायकस्य दृष्ट्या यदा विभावादयः साधारणीकृताः भवन्ति तदा सत्त्वगुणस्य उद्रेकः भवति। सामाजिकेषु सहृदयेषु च रजस्तमसि निष्प्रभे भवतः। ततः यदा चेतः स्वस्थं भवति तदा सामाजिकः चिन्ता द्वेष ईर्ष्यादीनाम् उपरि उत्तिष्ठन् स्वात्मप्रकाशानन्दम् अनुभवति। एषा एव भोजकत्वस्य अवस्था भवति। अत्र चतुर्थः सिद्धान्तः अस्ति अभिनवगुप्तस्य अभिव्यक्तिवादः। अभिनवगुप्तः वेदान्तस्य अनुयायी अस्ति। यस्य सिद्धान्तः अभिव्यक्तिवादः अस्ति। रससूत्रस्य निष्पत्तिः इत्यस्य अर्थः अभिव्यक्तिः इति कथयति। संयोगः इत्यस्य अर्थः व्यङ्ग्यव्यञ्जकसम्बन्धः। अभिव्यक्तिवादस्य प्रमुखाः धारणाः सन्ति, ताः पश्यामः। अभिनवगुप्तः रसं व्यञ्जनायाः व्यापारं मन्यते। तस्य मते सहृदयानाम् अन्तःकरणेषु केचन भावाः नित्यवासनया संस्काररूपेण च सर्वदा विद्यमानाः भवन्ति। विभावादिभिः सहृदयेषु स्थितः वासनारूपिणः स्थायीभावः जागृति। एते जाग्रतः स्थायीभावाः एव सामाजिकेभ्यः रसस्य अनुभूतिं कारयन्ति। यथा मृत्तिकायां सूक्ष्मतया स्थितः गन्धः जलस्य प्रोक्षणेन व्यज्यते, तथैव सहृदयेषु वासनारूपेण निरन्तरं विद्यमानः स्थायीभावः विभावादीनां संयोगेन अभिव्यज्यन्ते।
अभिनवगुप्तेन व्यञ्जना इति अवधारणा संस्थापिता। अत्र चत्वारः सिद्धान्ताः वर्तन्ते। एतेषु चतुर्षु रससूत्रसम्बन्धेषु सिद्धान्तेषु अभिनवगुप्तस्य सिद्धान्तः श्रेष्ठः विद्यते। यतः भट्टलोल्लटः अनुकार्ये रसस्य निष्पत्तिं मन्यते, परन्तु सामाजिकेभ्यः किमपि स्थानं न प्रदत्तम्। श्रीशङ्कुकेन अनुमान आधारेण सामाजिकेषु रसानुभूतिप्राप्तिः वर्णिता, तत्तु न समीचीना। भट्टनायकस्य भोजकत्वभावकत्वयोः व्यापारद्वयं शास्त्रेण सह न सङ्गच्छते। अभिनवगुप्तस्य अभिव्यक्तिवादः सामाजिकानां रसानुभूत्याधारितो भवति। रसस्य सहृदयनिष्ठरूपस्य प्रतिष्ठापनम् आस्वादनरूपप्रतिपादनञ्च एतेन कृतं वर्तते। अतः अभिव्यक्तिवादः एव श्रेष्ठः इति सर्वैः विद्वद्भिः स्वीकृतः। धन्यवादः।